यद्भूतं यच्च भव्यम् उदामृतत्वस्येष नः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागिश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादो द्वावोदयेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामत् शासनानशने अभि तस्मात् विराडजायत विराजो अधिपूरुषः जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तोऽस्यासीदाज्यम् ग्रीष्म इद्म शरद्धविः सप्तास्यासं परिधयः त्रिसप्तसमिधः कृताः देवायद्यज्ञं दन्वाणाः अबध्नन् पुरुषं पशुम् यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः देवा अयजन्त साध्या ऋषयश्च ये
तस्माद्यज्ञात् सर्वहुतः संभृतं पृषदाज्यम् पशोऽग्नस्ताग्नश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजु చక్రమా హరిచక్రమా చక్రమా హరిచక్రమా వక్రమైన ధనుజుల వక్కలించవో చక్రమా హరిచక్రమా